श्रीमन्नारायणीयं दशकं 24 प्रह्लादचरितम्। हिरण्याक्षे पौत्री रवरवपुषा देव भवता हते शोकक्रोध क्लपितधृतिरेतस्य सहजः। हिरण्यप्रारम्भः कशिपुरमराराति सदसि प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो विधातारं घोरं सकलु तपसि त्वानिचिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रात् अहरत दिवं त्वामगणयन् निहन्तुं त्वां भूयः तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्रापि अखिलभुवनान्ते च मृगयन् वियायातं मत्वा सकलुजितकाशी निववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापानेः अधिगतभवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्य त्वयि रतिं जगत्त्वद्भक्तानां वरद परमोदाहरणतां सुरारीणां हास्यं तव चरणदास्यं निजसुते स दृष्ट्वा दुष्टात्मा कुरुभिरशिशिक्ष चिरममुम् गुरुप्रोक्तं चासो विदमिदमभद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृते अदितेषु श्रेष्ठं किमिति परिपृष्टेत्तनये भवद्भक्तिं वर्याम् अभिगदति पर्या कुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिवदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमतितो दिग्गजगणैः महासर्पैर्दृष्टोऽपि अनशनगराहारविदुतः गिरीन्द्रावक्षिप्तोऽपि अहः परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न पीडामभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनको गुरुक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान्दैत्यतनयां भवद्भक्तेस्तत्त्वं परममपि विज्ञानम् अशिषत् पिता शृण्वन् बाल प्रकरमखिलं त्वत्स्तुतिपरं रुषान्दप्राहैनं कुलहतककस्ते बलमिति बलं मे वैकुण्ठः तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरो ह्यमगदीत् अरे क्वासौ क्वासौ सकलजगदात्मा हरिरिति प्रभन्ते स्म स्तम्भं चलितकरवालो दितिसुतः
अतः पश्चाद्विष्णो न हि विदितुम् ईशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय मां नारायणा अखिलगुरो भगवान् नमस्ते।